துலாம் ராசி, துலா லக்னம். சித்திரை 3, 4, சுவாதி, விசாகம் 1, 2, 3 இவைகள் துலா ராசியில் வரும். ஆகவே துலா ராசியில் பிறந்தவர்கள் அல்லது இதிலே லக்னம் பிறந்த நேரமாக இருந்து துலா லக்னத்தில் பிறந்தவர்கள் நாம் கேட்க வேண்டிய மந்திரம். ராஜதர்மான் பிரவக்ஷ்யாமி யதா விருத்தோ பவேன் ந்ருபக சம்பவஸ்ச யதா தஸ்ய சித்திஸ்ச பரமாயதாக பிராமம் பிராப்தேன சம்ஸ்காரம் க்ஷத்ரியேன யதா விதி சர்வஸ்யாஸ்ய யதா நியாயம் கர்த்தவ்யம் பரிரக்ஷணம் ராஜகே ஹி லோகே அஸ்மின் சர்வதோ வித்ருதோ பயாத் ரக்ஷார்த்தமஸ்ய சர்வஸ்ய ராஜா நமஸ்ருஜத் பிரபுः இந்திராநிலயமார்காணாம் அக்னேஸ்ச வருணஸ்ய ச சந்திரவித்தேசயோஸ்சைவ மாத்ரா நிர்ஹ்ருத்ய சாஸ்வதீः யஸ்மாதேஷாம் சுரேந்திராணாம் மாத்ராப்யோ நிர்மிதோ நிருபக தஸ்மாதபி பவத்யேஷ சர்வபூதானி தேஜசா தவத்யாதித்யவச்சைஷ சக்ஷும்ஷி ச மனாம்சி ச ந சைனம் புவி சக்னோதி கஷ்சிதப்யபிவீக்ஷிதும் சோக்னிர்பவதி வாயுश्च சோர்கः சோமः ச தர்மராட் ச குபேரக ச வருணக ச மகேந்திரக பிரபாவதக பாலோ அபி நாவமாந்தவ்யோ மனுஷ்ய இதி பூமிபக மகதி தேவதா ஹ்யேஷா நரரூபேண திஷ்டதி ஏகமேவ தகத்யக்னிர்நரம் துருவசர்ப்பிணம் குலம் தகதி ராஜா அக்னி சபசுத்ரவ்ய சஞ்சயம் காரியம் சோவேக்ஷ சக்திம் ச தேசகாலௌ ச தத்வதக குருதே தர்ம சித்யர்த்தம் விஸ்வரூபம் புனః புனः யஸ்ய பிரசாதே பத்மா ஸ்ரீர்விஜயஸ்ச பராக்கிரமே மிருத்யுश्च வசதி क्रोधे सर्वतेजोमयो हीशः तं यस्तु त्वेष्टि सम्मोहात्स विनश्यत्य संशयं तस्य ह्यासु विनाशाय राजा प्रकुरुते मनः तस्माद् धर्मं यमिष्टेषु स व्यवस्येन्नराधिपः अनिष्टं चाप्यनिष्टेषु तं धर्मं न विचालयेत् तस्यार्थे सर्वभूतानां गोप्तारं धर्ममात्मजं तदर्थं ब्रह्मतेजोमयं दण्डमसृजत्पूर्वमीश्वरः तस्य सर्वाणि भूतानि स्थावराणि चराणि च भयाद्भोगाय कल्पन्ते स्वधर्मात् न चलन्ति च तं देशकालो शक्तिं च विद्यां चावेक्ष्य तत्त्वतः यथार्हतः सम्प्रणयेन्नरेष्मन्यायवर्तिषु स राजा पुरुषो दण्डः स नेता शासिता च सगा चतुर्नामाश्रमाणां च धर्मस्य प्रतिभूः स्मृतः दण्डः सास्ति प्रजाः सर्वा दण्ड एवाभिरक्षति दण्डः सुप्तेषु जागर्ति दण्डं धर्मं विदुर्भूताः समीक्ष्य स द्रुतगः सम्यक् सर्वा रञ्जयति प्रजाः असमीक्ष्य प्रणीतस्तु विनाशयति सर्वतः यदि न प्रणयेद्राजा दण्डं दण्ड्येष्वतन्त्रितः शूले मत्स्यानि वा पक्ष्यन् दुर्बलान् बलवत्तराः अद्यात्कागप्रौढाशं स्वाचलिग्याद्दविस्तदा स्वाम्यं च न स्यात् कस्मिंश्चित् प्रवर्तेदादरोत्तरं सर्वो दण्डजितो लोको दुर्लभो हि शुचिर्नरः दण्डस्य हि भयात् सर्वं जगद्भोगाय कल्पते देवता नवगन्धर्वा रक्षांसि पतकोरगाः तेऽपि भोगाय कल्पन्ते दण्डेनैव निपीडिताः दुष्येयुः सर्ववर्णाश्च भिद्यरन् सर्वसेतवः सर्वलोकप्रकोपश्च भवेद् दण्डस्य विप्रमाद् यत्र स्यामो लोकिताक्षो दण्डश्चरति पापः प्रजास्तत्र न मुह्यन्ति नेता चेत्साधुपश्यति तस्यासुः सम्प्रणेतारं राजानं सत्यवादिनं
समीक्षकारिणं प्राज्ञं धर्मकामार्थकोविदं तं राजा प्रणयन् सम्यक् त्रिवर्गेणाभिवर्तते कामात्मा विषमक्षुत्रो दण्डेनैव निगण्यते दण्डो हि सुमहत्तेजो दुर्धरश्चाकृतात्मभिः धर्मात् विचलितं हन्ति नृपमेव शमान्दवम् ततो दुर्गं च राष्ट्रं च लोकं च सचराचरम् अन्तरिक्षगतां चैव मुनीन् देवांश्च पीडयेत् स्वसहायेन मूढेन लुप्तेन कृतबुद्धिना न शक्यो न्यायदो नेतुं सक्तेन विषयेषु चगा शुचिना सत्यसन्धेन यदा शास्त्रानुसारिणाः प्रणेतुं शक्यते दण्डकः सुसहाव्येन धीमताः स्वराष्ट्रे न्यायवृत्तस्याद्भृशद्दण्डश्च सदृशु सुगृस्वजिग्मस्निग्धेषु ब्राह्मणेषु क्षमान्वितः एवं वृद्धस्य नृपदेहे शिलोञ्चेनाभिजीवतः विस्तीर्यते यशो लोके तैलबिन्दुरिवाम्बसि अतस्तु विपरीतस्य नृपदेरजिदात्मनः संक्षिप्यते यशो लोके कृतबिन्दुरिवाम्बसिः स्वे स्वे धर्मे निविष्टानां सर्वेषामणुपूर्वशः वर्णानामाश्रमाणां च राजा सृष्टो अभिरक्षिताः तेन यद्यस्य सब्रुद्ध्येन कर्तव्यं रक्षता प्रजाः तत्तत्त्वोऽहं प्रवक्ष्यामि यथा वदनुपूर्वशः ब्राह्मणान् पर्युपासीद भ्रातरुत्थाय पार्थिवः त्रैविध्यवृद्धान् विदुषस्तिष्ठ तेषां च शासने वृत्तांश्च नित्यं सेवेद विप्रान् वेदविदः शुचीने वृत्तसेवीः सततं रक्षोभिरभिपूज्यते तेभ्यो अधिगच्छेद्विनयं विनीतात्मा अभिनित्यसगा विनीतात्मा हि नृपतिर्न विनश्यति गर्गिचित् भगवो अभिनयात् नष्टा राजा नगा सवरिश्चदाः मनस्ता अभिराज्यानि विनयात् प्रतिपेतिरे वेणो विनष्टो अभिनयात्मभूषश्चैव पार्थिवः सुधापैजवनश्चैव सुमुखो निमिरेवचाः मृदुस्तु विनयाद्राज्यं प्राप्तवान् मनुरेव च कुबेरश्च धनैश्वर्यं ब्राह्मण्यं चैव गादिजग त्रैविद्याप्यस्त्रयीं विद्यां दण्डनीतिं च शाश्वतीं पान्वीक्षीं चात्मविद्यां वाक्तारम्भांश्च लोकदः इन्द्रियाणां जये योगं समाधिष्ठेद्दिवासिनं जितेन्द्रियो हि शक्नोति वशेत् स्थापयितुं प्रजाः दशकामसमुत्थानि तदा अष्टौ क्रोधजानि च व्यसनानि दुर्रन्तनानि प्रयत्नेन विवर्जयेत् कामजेषु प्रसक्तो हि व्यवसरेषु महीपतिः वियुज्यते अर्थधर्माभ्यां क्रोधजयेष्वात्मनैवतुः मृगया अक्षो दिवा स्वप्नः परिवादस्त्रियो मदः दौर्यत्रिकं वृदाट्या च कामजो दशको गणः पैशून्यं साहसं द्रोग ईर्ष्या असूया अर्थदूषणं वाग्दण्डजं च पारुष्यं क्रोधजो अभिगणोष्टकः तयोरप्येतयोर्मूलं यं सर्वे कवयो विदुः तं यत्नेन जयेत् लोभं तज्ञा वेदा उभौ गणौ पाणमक्षागा स्त्रियश्चैव मृगया च यथाक्रमम् एतद् कष्टतमं विद्याद् चतुष्कं कामजे गणे दण्डस्य पादनं चैव वाक्पारुष्यार्थदूषणे क्रोधजे अपि गणे विद्याद् कष्टमेतत्त्रिकं सदा सप्तकस्यास्य वर्गस्य सर्वत्रैवानुषङ्गिणः पूर्वं पूर्वं गुरुतरं विद्याद्य शमात्मवान् व्यसनस्य च मृद्योश्च व्यसनं कष्टमुच्यते व्यसनं यद अदो व्रजति स्वर्यात्यव्यसनी मृदः मौलान् शास्त्रविदः सूरान् लब्धलक्षान् कुलोद्भवान् सचिवान् सप्तचाष्टो वा प्रकुर्वीद परीक्षितान् अपि यद् सुकरं कर्म तदप्येकेन दुष्करं विशेषतो आसहायेन किं तु राज्यं महोदयं तैः सार्धं चिन्तयेन्नित्यं सामान्यं सन्धि विग्रहं स्थानं समुदयं कुप्तिं लब्धप्रशमनानि च तेषां स्वं स्वमभिप्रायमुपलभ्य पृथक् पृथक् समस्तानं च कार्येषु विदद्याद्धिरमात्मनः सर्वेषां तु विशिष्टेन ब्राह्मणेन विवस्थिताः मन्त्रयेत् परमं मन्त्रं राजा षड्गुण्यसंयुतं नित्यं तस्मिन् समास्वस्तक सर्वकार्याणि निक्षिपेत् तेन सार्धं विनिश्चित्य ततः कर्म समारभेत्
अन्यापि प्रकुर्वीद शुचेन प्राज्ञानवस्थितान् सम्यगर्थः समाहर्द्रूणमाद्यान् सुपरीक्षितान् निर्वर्तेतास्य यावद्भिरिति कर्तव्यता नृभिः तावदो अदन्त्रितान् दक्षान् प्रकुर्वीद विचक्षणान् तेषामर्थेन युज्यैतः सूरान् दक्षान् कुलोद्गतान् सुचीनाकरकर्मान्ते बीरूढन्तर्निवेशने दूतं चैव प्रकुर्वीरः सर्वशास्त्रविशारदम् इंगितागारचेष्टज्ञं शुचिं दक्षं कुलोद्गतम् अनुरक्तः शुचिर्दक्षः स्मृतिमान् देशकालविद् पपुष्मान् वीरवीर्वाग्मी दूतो राज्ञः प्रशस्यते अमात्ये दण्ड आयत्तो दण्डे वैनैकी क्रिया नृपदौ कोसराष्ट्रे च दूतेशन्दीविपर्ययौ दूत एव हि सन्दत्ते पिनद्येव च संहतान् दूतस्तद् कुरुते कर्म भिद्यन्ते येन मानवः स विद्यादस्य कृत्येषु निर्गूढेङ्गिरचेष्टितैः आकारमिङ्गिरं चेष्टां प्रत्येषु च चिकीर्षितम् बुद्ध्वा च सर्वं तत्त्वेन परराजचिकीर्षितं तदा प्रयत्नमादिष्टेद्यदात्मानं न पीडयेत् जाङ्गलं सस्यसम्पन्नमार्यप्रायमणाविलं रम्यमाणरसामन्तं स्वाजीव्यं देशमावसेद् धन्वदुर्गं महीदुर्गमब्दुर्गं वाक्षमेव वा नदुर्गं गिरिदुर्गं वा समाश्रित्य वसेत्पुरम् सर्वेण तु प्रयत्नेन गिरिदुर्गं समाश्रयेद् येषां हि बाहुगुण्येन गिरिदुर्गं विशिष्यते त्रीन् ह्यात्यान्याश्रिता त्वेषां मृगकर्ताश्रयाप्सराग त्रीन् युत्तराणि क्रमशः प्लवङ्गमणरामराग यथा दुर्गाश्रितानेतान्नो बहिं सन्ति शत्रवगा तदा अरयो न किं सन्ति नृपं दुर्गसमाश्रितम् एकशतं योजयति प्राकारस्थो धनुर्धरः शतं दशसहस्राणि तस्मात् दुर्गं विधीयते तस्यादायुधसम्पन्नं धनधान्येन वाहनैः ब्राह्मणैः शिल्पिभिर्यन्त्रैर्वसेनोदकेन च तस्य मध्ये सुपर्याप्तं कारयेद् गृहमात्मनः गुप्तं सर्वऋतुगं शुभ्रं जलवृक्षसमन्वितं तदत्यास्योद्वहेद्भार्यां सुवर्णां लक्षणान्वितां कुले मगधि सम्पूतां कृत्यां रूपगुणान्वितां पुरोहितं च कुर्वीद वृणुयादेव च ते अस्य गृह्यानि कर्माणि कुर्युर्वैतानिकानि च यजेत राजा कृतभिर्विविधैराप्तदक्षिणैः धर्मार्थं चैव विप्रेप्यो दत्यात् भोगान्तराणि च वत्सरिकमाप्तैश्च राष्ट्रादाहारयेत् बलिं स्याच्छाम्नाय परे लोके वर्तेत पितृवत्तृषु अध्यक्षान् विविधान् कुर्यात् तत्र तत्र विभश्चिरगत्ते अस्य सर्वान् यवेक्षैरनृणां कार्याणि कुर्वताम् आवृत्तानां गुरुकुलात् विप्राणां पूजको भवेत् नृपाणाम् अक्षयो ह्येषनिधिर्ब्रह्मा अभिधीयते न तं स्थेना न चामित्रा करन्ति न च नश्यति तस्माद् राज्ञा निदातव्यो ब्राह्मणेष्वक्षयोदिति न स्कन्दतेन व्यततेन विनश्यति गर्गिचित् वरिष्ठमग्निहोत्रेभ्यो ब्राह्मणस्य मुखे कुतं समम ब्राह्मणे दानं द्विगुणं ब्राह्मण ब्रुवे प्राधीते सतसाकस्रमणन्तं वेदपारगे पात्रस्य हि विशेषेण श्रद्धदानतयैव च अल्पं वा बहु वा प्रेत्य दानस्य फलमश्नुते देशकालविधानेन द्रव्यं श्रद्धासमन्वितं पात्रे प्रदीयते यत्तु तत्तर्मस्य प्रसादनं समोत्तमादमै राजा त्वाहूदकपालयन् प्रजाः न विवर्तेत सङ्ग्रामाद् क्षात्रं धर्ममनुस्मरन् सङ्ग्रामेष्वनिवर्तित्वं प्रजानां चैव पालनं शुश्रूषा ब्राह्मणानां च राज्ञां श्रेयस्करं परम् आगवेषु विदोऽन्योन्यं जिगांसन्तो महीषितः बुद्धिमाना परं शक्त्या स्वर्गं यान्त्यपराङ्मुखाः न कूढैरायुधैर्हन्याद्युध्यमानो रणे रिपून् न कर्णिभिर्नाभिदिग्धैर्नाग्निजिह्वलिततेजनैः न चाहन्याद् स्थलारूढं न क्लीबं न कृताञ्जलिं न मुक्तकेशं नाशीनं न तवास्मीति वाद्यं न सुप्तं न विषं नागं न नग्नं न निरायुधं नायुध्यमानं पश्यन्तं न परेण समागतं नायुधो व्यसनप्राप्तं नार्तं नादिपरीक्षितं
न पीदं न परावृत्तं सदां धर्ममनुस्मरन् यस्तु पीदगा परावृत्तगा सङ्ग्रामे हन्यते परैः वद्दुर्यद्दुष्कृतं किञ्चित् तत्सर्वं प्रतिपद्यते यत्सास्य सुकृतं किञ्चिदमुत्रार्थमुपार्जितं वर्ता तत्सर्वमादत्त परावृत्तहतस्यतुः रदास्वं हस्तिनं छत्रं तनं धान्यं पशुं स्त्रियगा सर्वद्रव्याणि गोप्यं च यो यज्ञति तस्य तद् राज्यस्य तद्युरुद्धारमित्येष वैदिकी स्तुतिः राज्या च सर्वयोधेभ्यो दातव्यमप्रुदर्जितम् येषोऽनुभस्कृतः प्रोक्तो योधधर्मः सनातनः अस्मात् धर्मान्नस्य वेदक्षत्रियो gnन्न रिपूणे अलब्धं चैव लिप्ते स लब्धं रक्षात् प्रयत्नदः रक्षितं वर्धयेच्चैव वृद्धं पात्रेषु निक्षिपेत् एतच्चतुर्विधं विद्यात् पुरुषार्थप्रयोजनम् अस्य नित्यमनुष्ठानं सम्यक् कुर्याददन्त्रितः अलब्धमिच्छेद्दण्डेन लब्धं रक्षेदवेक्षया रक्षितं वर्धयेत् वृद्धया वृत्तं पात्रेषु निक्षिपेत् नित्यमुत्यदण्डस्यान्नित्यं विवृध पौरुषः नित्यं संवृद संवार्यो नित्यं चित्रानुसार्यरे नित्यमुद्यलदण्डस्य कृष्णमुद्विजते जगत् तस्मात् सर्वाणि भूतानि दण्डेनैव प्रसादयेत् अमायैव वर्तेत न कथं च न मायया बुद्धेदारिप्रयुक्तां च मायां नित्यं सुसंवृतः नास्ति चित्रं परो विद्याद् चित्रं परस्य च ऊहेर्कूर्मैवाङ्गानि रक्षेद्वीवरमात्मनः भगवच्चिन्तयेदत्तान् सिग्मवत्स पराक्रमे मृगवत्सावलुम्पेत ससवत्स विनिष्पतेत् एवं विजयमानस्य अस्य स्युः परिबन्धिनः तानानयद्वशं सर्वान् समाधिविरुपक्रमैः यदि ते सुनदिष्टे युरुपायैः प्रथमैस्त्रिभिः दण्डेनैव प्रसज्ञैदां शनगैर्वशमानयेत् सामादीनामुपायानां चतुर्णामपि पण्डिताः सामदण्डो प्रशंसन्ति नित्यं राष्ट्राभिवृत्तये यदोद्धरति निर्दाता कक्षं धान्यं च रक्षति तदा रक्षयन् नृपो राष्ट्रं गण्याश्च परिबन्धिनः मोहाद्राजा स्वराष्ट्रं यः कर्षयद्यवेक्षयाः सोचिरात् प्रशस्यते राज्याज्जीविताश्च स बान्धवः शरीरकर्षणात् प्राणाः क्षीयन्ते प्राणिनां यथा तदा राज्यामपि प्राणाः क्षीयन्ते राष्ट्रकर्षणात् राष्ट्रस्य सङ्ग्रहे नित्यं विधानमिदमाचरेत् सुसङ्गृहीतराष्ट्रैः पार्थिवः सुखमे दते तयोस्त्रयाणां पञ्चानां मध्ये गुल्ममधिष्ठितं तदा ग्रामसदानं च कुर्यात् राष्ट्रस्य सङ्ग्रहं ग्रामस्याधिपतं कुर्यात् दशग्रामपदिं तदा विंशतिशं सदेशं सहस्रपदिमेव च ग्रामादोषान् समुत्पन्नान् ग्रामिकः शनकैः स्वयं संसेद्ग्रामदशेषाय दशेशो विंशतिशिने विंशतिशस्तु तत्सर्वं सदेशाय निवेदयेत् संसेद्ग्रामसदेशस्तु सहस्रपदये स्वयं यानि राजप्रदेयानि प्रत्येकं ग्रामवासिभिः अन्नपानेन्दनादीने ग्रामिकस्थान्यवाप्नुयात् दशीकुलं तु पुञ्जीर विंशी पञ्चकुलानि च ग्रामं ग्रामसदाध्यक्षः सहस्राधिपतिः पुरं तेषां ग्राम्यानि कार्याणि पृथक् कार्याणि चैव हि राज्ञोऽन्यसचिवकः स्निग्धस्थानि पश्येततन्त्रितः नगरे नगरे चैकं कुर्यात् सर्वार्थचिन्तकम् उच्चैः स्थानं गौररूपं नक्षत्राणामिव ग्रहं सताननु परिग्रामेत् सर्वानेव सदा स्वयं तेषां वृत्तं प्रणीयात् सम्यग् राष्ट्रेषु तच्चरैः राज्ञो हि रक्षाधिकृताः परस्वादायिनः सटाः वृत्त्या भवन्ति प्रायानेतेभ्यो रक्षेति मा प्रजाः ये काजिकेभ्यो अत्तमेव गृह्णीयुः पापचेतसः तेषां सर्वस्वमादाय राजा कुर्यात् प्रभाषणम् राजा कर्मसु युक्तानां श्रीराम प्रेष्ठजनस्य च प्रत्येकं कल्पयेत् वृत्तिं स्थानं कर्मानुरूपतः पणोदेयो अवकृष्टस्य षडुद्दृष्टस्य वेतनं षान्मासिकस्तद अच्छादो धान्यद्रोणस्तु मासिकः क्रयविक्रयमध्वानं भक्तं च सवरीव्ययं योगक्षेमं च सम्प्रेक्ष्य वणिजोदापयेत् कराणिं यदा बलेन युज्येत राजा कर्ता च कर्मणां तदा अवेक्षिर्वो राष्ट्रे कल्पयेत् सततं करान्
यदा अल्पाल्पमदन्त्यात्यं वार्यो गोवत्सषडत्पदाग तदा अल्पाल्पो गृहीतव्यो राष्ट्रात् राज्ञाब्धिगगाकराग पञ्चाशद्भाग आदेयो राज्ञा पशुगिरण्ययोगो धान्यानामष्टमो भागः षष्ठो द्वादश एव भाग आदिदीदादषड्भागं ध्रुवान् समदु सर्पिषां गन्धौषधीर सानां च पुष्पमूलबलस्य च पत्रशाकतॄणानां च चर्माणां वैदलस्य च मृण्मयानां च पाण्डानां सर्वस्यास्ममयस्य च म्रियमाणो अप्याददीदन राजा श्रोत्रियाद्गरं न च क्षुधा अस्य संसीद श्रोत्रियो विषय वसन् यस्य राज्ञस्य विषये स्वस्त्रयस्तीति क्षुधाः तस्यापि दक्षुधा राष्ट्रमचिरेणैव सीदधीः सुधवृत्ते विदित्वा अस्य वृत्तिं धर्म्यां प्रवकल्पयेद् संरक्षेद् सर्वदच्चैनं पिता पुत्रमिवौरसम् संरक्ष्यमाणो राज्ञायं कुरुते धर्ममन्वगं तेनायुर्वर्धते राज्ञो द्रविणं राष्ट्रमेव च यत्किंचिदपि वर्षस्य तापयेद्गरसज्जितं व्यवहारेण जीवन्तं राजा राष्ट्रे पृथग्जनं कारुकान् शिल्पिनश्चैव शूद्रांश्चात्मोपजीविनः एकैकं कारयात् कर्ममासी मासी महीपतिः नोचिन्त्यादात्मनो मूलं परेषां चादिदृष्णया उच्चिन्दन् ह्यात्मनो मूलमात्मानं दांश्च पीडयेत् दीक्ष्णैश्चैव मृदुश्च स्यात् कार्यं वीक्ष्य महीपतिः दीक्ष्णश्चैव मृदुश्चैव राजभवति सम्मदः अमात्यमुख्यं धर्मज्ञं प्राज्ञं दान्तं कुलोद्गलं स्थापयेदासने तस्मिन् किन्न कार्ये क्षते नृणाम् एवं सर्वं विधायै दमिदीकर्तव्यमात्मनः युक्तश्चैवाप्रमत्तस्य परिरक्षयति महागा प्रजागा विक्रोशन्त्यो यस्य राष्ट्रात् क्रियन्ते तस्युभिः प्रजागा सम्भस्यतकः सपृद्यस्य मृतकः सनतु जीवति क्षत्रियस्य परो धर्म प्रजानामेव पालनं निर्दिष्टबलभोक्ता हि राजा धर्मेण युज्यते उत्थाय पश्चिमे यामे कृतशौचसमाहितः उदाग्निर्ब्राह्मणंश्चार्या प्रविशत्य शुभां सभां तत्र स्थितप्रजा सर्वागा प्रतिनन्त्य विसर्जयेत् विसृज्य च प्रजागा सर्वा मन्त्रयाच्च मन्त्रिभिः गिरिपृष्ठं समारुह्य प्रासादं वारहोगतः अरण्ये नीशलाके वा मन्त्रयेदविभावितः तस्य मन्त्रं न जानन्ति समागम्य पृथग्जनाः स कृष्णां पृथिवीं भुङ्क्ते कोशगेनो अपि पार्थिवः जडमूकान्दपतिकारं स्थैर्यज्ञौनान् वयो अधिकान् श्रीम्लश्च व्याधिदव्यङ्गान् मन्त्रकाले अपसारयत् बिन्दन्त्यवमता मन्त्रं धैर्यज्ञोणस्तदैव च स्त्रियश्चैव विशेषेण तस्मात् तत्रातृतो भवेत् मध्यन्दिने अर्धरात्रे वा विश्रान्तो विगतक्लमः चिन्तयेत् धर्मकामात्तान् सार्धं तैरेव एव वा परस्परवृद्धानां तेषां च समुपार्जनं कन्यानां सम्प्रदानां च कुमाराणां च रक्षणं दूतसम्प्रेषणं चैव कार्यशेषं तथैव च अन्तःपुरप्रचारं च प्रणितीनां च चेष्टितं कृष्णं चाष्टविधं कर्म पञ्चवर्गं च तत्त्वतः अनुरागापरागौ च प्रचारं मण्डलस्य च मध्यमस्य प्रचारं च विजिगीषोश्च चेष्टितम् उदासीनप्रचारं च शत्रोश्चैव प्रयत्नतः यदा प्रकृतयो मूलमण्डलस्य समासतः अष्टौ चान्यागा समाख्याता द्वादशैव तुदागा स्मृतागा अमाद्यराष्ट्रदुर्गार्थदण्डाज्ञागा पञ्चशापरागा प्रत्येकङ्गदिदाख्यतागा संक्षेपेण द्विसप्ततिः अनन्तरमरिं विद्याधरिसेविनमेव च हरेरनन्तरं मित्रमुदासीनं तयोः परं तान् सर्वानपि सन्दत्यात् सामादिविरुपक्रमैः व्यस्तैश्चैव समस्तैश्च पौरुषेण नयेन च सन्धिं च विग्रहं चैव यानमासनमेव च द्वैतीभावं संशयं च षड्गुणांश्च दयत्सल आसनं चैव यानं च सन्धिं विग्रहमेव च कार्यं वीक्ष्य प्रयुज्येदद्वैतं संश्रयमेव च सन्धिं तु द्विविधं विद्यात् राजा विग्रहमेव च उभयानासने चैव द्विविधः संश्रय
स्मृतः समानयानकर्मा च विपरीतस्तदैव च तदा द्वायति संयुक्तसन्धिज्ञेयो द्विलक्षणः स्वयं कृतश्च कार्यात्तमकाले काल एव वा मित्रस्य चैवापकृते द्विविधो विग्रहः स्मृतः एकाकिनश्चात्यैके कार्ये प्राप्ते यदृश्यया सद्गतश्च च मित्रेण द्विविधं ज्ञानमुच्यते क्षीणस्य चैव क्रमशो दैवाद् पूर्वकृतेन वा मित्रस्य च अनुरोधेन द्विविधं सुसमासनम् बलस्य स्वामिनश्चैव स्थितिः कार्यार्थसिद्धये द्विविधं कीर्तयेद्वैदं षाड्गुण्यगुणवेदीभिः अर्थसम्पादनार्थं च पीड्यमानस्य शत्रुभिः साधुषु व्यपदेशश्च द्विविध संश्रयस्मृतः यदावगच्छेदायत्यामाधिक्यं ध्रुवमात्मनः तात्वे चाल्पिकां पीडां तदा सन्तिं समाश्रयेत् यदा प्रकृष्टा मन्येत सर्वास्तु प्रकृतिपुरुषम् अद्युच्चरितं तदात्मानं तदा कुर्वीत विग्रहम् यदा मन्येत भावेन गृष्टं पुष्टं बलं स्वगं परस्य उपरीतं च तदा यायाद्रिपुरं प्रति यदा दुस्यात् परीक्षेणो वाहनेन बलेन च तदा शीतप्रयत्नेन शनैः सान्त्वयन्नरीन् मन्येदारिं यदा राजा सर्वदा बलवत्तरं तदा द्विधा बलं कृत्वा साधयेत् कार्यमात्मनः यदा परबलानां तु गमनीयतमो भवेत् तदा दुःसंश्रयेत् क्षिप्रं धार्मिकं बलिनं नृपं निग्रहं प्रकृतीनां च कुर्याद्यो हरिबलस्य च उपसेवेदं नित्यं सर्वयत्नै गुरुं यदा यदि तत्रापि सम्पस्य दोषं संश्रयकारिदं युद्धमेव तत्रापि निर्विसङ्गः समाचरेत् सर्वोपायैस्तदा कुर्यान्नीतिज्ञ पृथिवीपदिये यदा स्याप्यधिकानस्युर्मित्रोदासीनशत्रवः आयतिं सर्वकार्याणां तदात्वं च विचाचरेत् अतीतानां च सर्वेषां गुणदोषौ न तत्त्वतः आयद्यां गुणदोषजस्तदा द्वे क्षिप्रनिश्चयः अतीते कार्यशेषज्ञ शत्रुभिर्नाभिभूयते यदैनं नाभिसन्त्युर्मित्रोदासीनमशत्रुगा तदा सर्वं संविदध्यादेषु समाशिको नयगा ददातु यानमादिष्टे धरिराष्ट्रं प्रति प्रभु तदानेन विधानेन ययादरिपुरं शनैः मार्गशीर्षेषु वे मासी आद्यात्रामयीपतिः बाल्गुणं बालचैत्रं वा मासो प्रति यदा बलम् अन्येष्वपि तु कालेषु यदा पश्येत् ध्रुवं जयं तदा यायाद्विग्रह्यैव व्यसने चोद्दिदे रिपोः कृत्वा विधानं मूले तु यात्रिकं च यदा विधिः उपगृह्यास्पदं चैव चारन्न सम्यक् विधाय च संसोद्य त्रिविधं मार्गं षड्विधं च बलं स्वगं साम्परायिककल्पेन ययादरिपुरं प्रति सदृशे विनिमित्रे च गूढे युक्ततरो भवेत् गतप्रत्यागते चैव स हि कष्टतरो रिपुः तण्डव्यूहेन तन्मार्गं यायात्तु शकटेन वा वरागमकराभ्यां वा सूच्या वा गुरुडेन वा यदस्य वयमाशङ्कात् तदा विस्तारयेत् बलं पद्मेन चैव व्यूहेन निविशेद सदा स्वयं सेनापतिबलात्यक्तो सर्वदिक्षु निवेशयेद् यदश्च वर्यमाशङ्केत् प्राचीं तां कल्पयेद् दिशम् कुल्मांश्च स्थापयेदाप्तान् कृतज्ञज्ञान् समन्तरगस्थाने युद्धे च कुशलानपीरुण विकारिणः संगतान् योधये दल्पान् कामं विस्तारयेद् बहून् सूच्या वज्रेण चैवैदान् योगेन व्युग्ययोदयेद् चन्दनास्वैः समे युद्धे तनूपेणोद्विपैस्तदागा वृक्षकुल्मावृते चापैरसि चर्मायुधैः स्थलेः कुरुक्षेत्रांश्च मत्स्यांश्च पञ्चालां सुरसेनजान् दीर्घां लघूंश्चैव नरानग्रानिकेषु योजयेद् प्रकर्षयेत्फलं युज्यतां च सम्यक् परीक्षयेद् चेष्टाश्चैव विजानीयाद्रीन् योजयतामपीः उपरुद्ध्यारीमासीदराष्ट्रं चास्योपपीडयेद् दूषयेच्चास्य तदं याव षाण्णोदकैन्दणम् बन्ध्याच्चैव तडागानि प्राकारपरिगास्तदा समवस्कन्दयच्चैरं रात्ररुद्रासयत्तदा उपजप्यानुपसेवयद्बुद्ध्या दैव च तद् कृतमुक्ते च दैव युध्येत जयप्रयप्सुरभेदभिः तां नादानेन भेदेन समस्तैरथवा पृथक् विजेतुं प्रयते दारीन्न युद्धेन कदाचन अनित्यो विजयो यस्मात् दृश्यते युध्यमानयोगो पराजयस्य सङ्ग्रामे तस्मात् युद्धं विवर्जयेत्
त्रयाणामप्युपायानां पूर्वोक्तानामसद्भव तदा युध्यसम्पन्नो विजयेत रिपून् यथाग चित्वा सम्पूजयेद्देवान् ब्राह्मणान् चैव धार्मिकान् प्रदद्यात् परिहारार्थं ज्ञापयेतवयानि च सर्वेषां तु विदित्वैषां समासेन चिकीर्षितं स्थापयेत् तत्र त्वं स्वयं कुर्यात् समयक्रियाम् प्रमाणानि च कुर्वीत तेषां धर्मान् यथोदितान् रत्नैः च पूजयेदैनं प्रधानपुरुषैः च आदानमप्रियकरं दानं च प्रियकारम् अभीप्सितानामर्थानां काले युक्तं प्रशस्यते सर्वं कर्म इदमायत्तं विधाने दैवमानुष तयोर्दैवमचिन्त्यं तु मानुषे विद्यते क्रियाग दैवेन विधिना युक्तं मानुष्यं यत् प्रवर्तते परिक्लेशेन मगधा तदर्थस्य समादगं संयुक्तस्यापि दैवेन पुरुषकारेण वर्जितं विना पुरुषकारेण बलं क्षेत्रं प्रयच्छति चन्द्रार्कात्याग्रह वायुरग्निरापस्तथैव चायिकदैवेन साध्यन्ते पौरुषेण प्रयत्नदगा सगवा अपि व्रजेत्युक्तः सन्तिं कृत्वा प्रयत्नदगा मित्रं हिरण्यं भूमिं वा सम्पस्यं त्रिविधं फलम् पार्ष्णिग्राहं च सम्प्रेक्ष्य तदा ग्रन्थं च मण्डले मित्रा तदाप्यमित्रात्वा यात्रा बलमा स्वाप्नुयात् हिरण्यभूमिसम्प्राप्त्य पार्थिवो न ददे यदा मित्रं ध्रुवं लब्ध्वा कृशमप्यायदीक्षमम् धर्मत्यं च कृतज्ञं च दुष्टप्रकृतिमेव च अनुरक्तं स्थिरारम्भं लघुमित्रं प्रदर्श्यते प्राज्ञं कुलीनं सूरं च दक्षं दादरमेव च कृतज्ञं धृतिमन्तं च कष्टमाहुररिं युद्धागात् आर्यदा पुरुषज्ञानं शौर्यं करुणवेदिरागा स्थौलक्ष्यं च सततमुदासीनगुणोदयगा क्षेम्यां सस्यप्रदां नित्यं वस्पृद्धिकरीमपि परित्यजेन् नृपो भूमिमामात्तमविचारयन् आपदत्तं धनं रक्षोद्धारन् रक्षे धनैरपि आपदत्ते आत्मानं सदं रक्षेत् दारैरपि धनैरपि सख सर्वाकाशमुत्पन्नागा प्रसमीक्ष्यापदो पुरुषं संयुक्तां च वियुक्तां च सर्वोपायान् सृजेत्पुतगा उपेतारमुपेयं च सर्वोपायं च कृष्णशगा यतद्त्रयं समाश्रित्य प्रयते दात्तसिद्धये एवं सर्वमिदं राजा सकसं मन्त्र्यमन्त्रिभिः व्याम्यं व्याप्लुत्य मध्याह्ने भोक्तुमन्तःपुरं विशेद् तत्र आत्मभूतैः कालज्ञैरकार्यैः परिचारकैः सुपरीक्षितवन्नाद्यमध्याह्नमन्त्रैः विशापकैः विषग्नैरगतैश्चास्य सर्वद्रव्याणि योजयेद् शोधयेद् विषग्नानि च रत्नानि नियतो धारयेत् सदाग परीक्षितागा स्त्रियचैनं वचनोदगदूपणैः वेषाभरणसंशुद्धागा सुसेयु सुसमाहितागा एवं प्रयत्नं कुर्वीरयाणशय्यासनासने स्नाने प्रसादने चैव सर्वालङ्कारकेषु च उक्तवान् विग्रहश्चैव श्रीविरन्दपुरे केशवा विगृह्य तु यथा कालं पुनः कार्याणि चिन्तयेत् अलङ्कृतश्च सम्पस्येदा युधीयं पुनर्जलं वाहनानि च सर्वाणि शस्त्राण्याभरणानि च सन्ध्यां चोपास्य शृणुयादन्तर्वेष्मिनि शस्त्रकृत् रहस्याज्ञायिनां चैव प्रणितीनां च चेष्टितां गत्वा गच्छान्तरं त्वं यत् समनुज्ञाप्यतं जनं प्रविशेद्भोजनार्थं च स्त्रीवृद्धो अन्तःपुरं पुनः तत्र भुक्त्वा पुनः किञ्चित्तूर्यघोषैः प्रकर्षितः संविशेत्तमिदा कालमुद्दिष्टे च गदग्लभः एतद्विधानमादिष्टेदरोगः पृथिवीपतिः अस्वस्थः सर्वमेतत्तु भृत्येषु विनियोजयेत् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द